ोत्तमप्राप्तियोगः श्रीभगवानुवाच पूर्वमूलमदशाकम् अश्वस्तं प्राहुरव्ययम् चन्दां हि यस्य पर्णानि यस्तं स वेदविदु अदश्च प्रस्तुतास्तस्य शाकात् प्रवृद्धा विषयप्रवालाः अदशमूलाननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके नरूपमस्येय ततोपलभ्यते दान्तो मतादिर्न च सम्प्रतिष्ठा अश्वत्तमेन सुविरूढमूलम् असङ्गशस्त्रेण दुरेण चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहादितसङ्गदोषा आध्यात्मनित्या विनिवृत्ततामा

स्तानि कर्षति शरीरं व्यदवाप्नोति यच्च पुत्रा मतीश्वरः बृही द्वैतानि संव्याति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुःस्पर्श न च रशनम् ग्राणमेव च विषयानुपसेवते पुत्रामन्तं स्थितं वापि कुञ्जानां वा गुणान्वितं पश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनः शैनम् पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदा नित्यगतं तेजो

कूटस्तो उच्यते उत्तमपुरुषस्वन्यः परमात्मे तु धारुतः यो लोकत्रयमाविष्या विभत्य ईश्वरः यस्मात्क्षरमति दोऽहम् अक्षरादपि चोत्तमा अतोलोके वेदेश प्रतितः पुरुषोत्तमः व्योमामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वभावेन भारत इति गुह्यतमं शास्त्रं इदमुक्तं मया नग एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाः श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः हरि ओम् तत्तत् श्रीकृष्णा